श्रीमद्भगवद्गीता तृतीयस्कन्धः कर्मयोगम्। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तथेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता भयानका ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भा नैष्कर्म्यं पुरुषोऽच्युत्ने न च संन्यसनादेव सिद्धिं समधिगच्छति न कि कच्चिक्षणमपि चारुतिष्ठत्य कर्मकृत् कार्यते ह्यवचः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य ये आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः उच्यते यस्मिन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगमशक्तः स विचिष्यते नियतं कुरु कर्मत्वं ध्यायो हि अकर्मणः शरीर यात्रापि च ते न प्रसिद्ध्येत कर्मणः यज्ञातात् कर्मणो अन्यत्र लोकोऽयं कर्मबन्धन तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर सह यज्ञा प्रजा दृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रशविष्यत्वमेषवो अस्मिष्टकामधुक् देवान् भावयादानेन ते देवा भावयन्तु वः परस्परं भावयन्त श्रेयपरमवाप्स्यत इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः धैर्दत्तान् प्रधायैयो यो पुङ्क्ते स्तेन एव शः यज्ञाचिष्टाचिनः सन्तो मुष्यन्ते सर्वकिल्पिषैः पुञ्जते ते त्वकं भावा ये पशन्ति आत्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्धयति यः अकायुरिन्द्रियारामो मोकं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् तात्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेक कश्चन न चास्य सर्वभूतेषु कच्चिदर्थव्यपाश्रयः तस्मात् शक्तः सततं कार्यं कर्म समाचर अशक्तो हि याचरन् कर्म पराप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यस्य दाशरथि श्रेष्ठ तत्तदेवेदरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्तयेव च कर्मणि यदि हि अहं न वर्तेयं जादुकर्मणि यदन्द्रियः मम वर्त्मानुवर्धन्ते मनुष्या पार्थ सर्वचः।